श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तरितराणि तृणाय मेने स्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः, अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावत्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यमुस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। श्रीमद् वेदान्तदीपे तृतीये अविरोधाध्याये साधनाध्याये प्रथमः वैराग्यपादः। तत्र चतुर्थम् अधिकरणं सत्यं खलु? चतुर्थम् अधिकरणं तत्स्वाभाव्यापत्यधिकरणम्। अवरोहणं करोति जीवः, तदानीं यथेतमाकाशम् अनेवञ्च यथेतमाकाशम् इत्युक्तत्वात् आकाशादिभावं प्राप्यैव समागच्छति, तत्तद्भावं प्राप्यैव समायाति इत्यर्थः। यतोहि अयं जीवः स्वकीयकर्मफलभोगार्थं शिष्टकर्मफलभोगार्थं पुनः इमं मानवम् आवर्तं वारं वारं समागच्छति। तत्र यथा अस्मिन् भूलोके मनुष्यादिभावं प्राप्नोति, देवलोके देवभावं प्राप्नोति, तिर्यक् जन्तुरूपेण तिर्यक् भावं प्राप्नोति, कृमिकीटादिरूपेण भावं प्राप्नोति, तद्वदेव तत्र लोकात् लोकान्तरं गत्वा धूम्रादि मार्गे गत्वा आगमनपर्यन्तमपि यद्यद् लोकं प्रविशति तस्य तत्र तत्तल्लोके तत्तद्भावमेव प्राप्नोति, आकाशभावं वायुभावम् इत्यादि रूपेण। तद्भावं प्राप्नोति अथवा तत्सदृशो भवति इति विप्रतिपत्तेः संशयस्य संभवात् अत्र विचारः आरभ्यते निर्णयार्थम्। जीवः कर्मभोगार्थं कर्मफलभोगार्थं मनुष्यादिभावं प्राप्नोति, तत्तल्लोकात् आगमनमेव खलु, अतः केवलं तत्सादृश्यमेव अवाप्य समागच्छति इत्येतदेव वरम् अतः तत्तद्भावस्य अपेक्षा नास्ति
इति अभिप्रायस्य योग्यस्य विद्यमानत्वात् सर्वत्रापि तत्तद्भावं न प्राप्नोति इति च आशयः। अतः संशयस्य अत्र भवितुमर्हत्वात् तत्संशयनिवृत्तिः भवेत्, एककोटिकः निर्णयः भवेत्। अतः इदधिकरणम् आरब्धम्। तदत्र आदौ पारायणं धूमादिना चन्द्रमसम्प्राप्तस्य प्रत्यवरोह प्रकारः आम्नायते यथेतमाकाशम् आकाशाद्वायुः वायुर्भूत्वा सोमो धूमो भवति धूमो भूत्वा अभ्रं भवति अभ्रं भूत्वा मेघो भवति मेघो भूत्वा प्रवर्षति इति। अत्र आकाशादिभावः किं देवमनुष्यादिभाववत् आकाशादिशरीरत्वम् उत तत्सादृश्यापत्तिरिति संशयः। आकाशादिशरीरत्वमिति पूर्वः पक्षः श्रद्धायाः सोमराजभाववत् तत्र हि तत्तच्छरीरत्वमेवोच्यते। राद्धान्तस्तु आकाशादिप्राप्तौ सुखदुःखानुभवाभावात् तत्सादृश्यापत्तिरेव। सुखदुःखानुभवाय हि सोमादिशरीरत्वं सूत्रार्थस्तु तत्स्वाभाव्यापत्तिः उपपत्तेः। आकाशादि स्वाभाव्यं स्वभावस्य भावः स्वाभाव्यं सादृश्यं तस्य आपत्तिः उपपत्तेः। सुखदुःखानुभव अभावोपपत्तेः। चंद्रमसं धूम्रमार्गेण धूमादिमार्गेण उक्तरीत्या एव प्राप्नोति। चंद्रमसं लोकं प्राप्य च तत्र इंद्रादिलोके यावत् संपातम् उषित्वा प्रत्यवरोहति। तत्र अवरोहणप्रकारः अपि उक्तः। कथमागच्छति भूमिं प्रति इति चेत् आकाशम् आकाशाद्वायुः वायोः परस्तात् धूमो भवति। स्पष्टरूपेण वाक्यमपि वायुर्भूत्वा धूमो भवति धूमो भूत्वा अभ्रं भवति। अभ्रं नाम मेघः। मेघभावं प्राप्य तत्र जलरूपताम् अवाप्य भूमिं प्रविशति प्रवर्षति। मेघो भूत्वा प्रवर्षति। अत्र तत्तद्भावमेव प्राप्नोति इति चेत् वायुलोके वायुशरीरः आकाशलोके आकाशशरीरः अभ्रलोके अभ्रशरीरः। एवं वर्षासन्दर्भे जलशरीरः आयाति अनन्तरमेव अत्र पृथिवीशरीरो भवति पार्थिवशरीरं प्राप्नोति। अन्यभूतानां सम्बन्धस्यापि पूर्णरूपेण अत्र विद्यमानत्वात् पाञ्चभौतिकं देहं प्राप्नोति इति वक्तुं शक्यते। अतः तत्तद् रूपमेव तत्तद् भावमेव प्राप्नोति। भूत्वा भूत्वा इत्यपि स्पष्टरूपेण उपपादनात् अत्र देवमनुष्यादिभावः यथा जीवस्य भवति देव मनुष्य तिर्यक् स्थावरभावः यथा लोके भवति जीवस्य कृते स्वकीय कर्मानुरोधेन
तद्वत् आकाशभावं वायुभावं मेघभावं जलभावं च प्राप्य आगच्छति। नाम मेघशरीरः वायुशरीरः आकाशशरीरः एव तत्तत् लोके भूत्वा अग्रे सृत्वा अनन्तरम् अत्र समायाति इति अवरोहणक्रमः तद्भावप्राप्तिरेव इति खलु ज्ञायते इत्युक्तं। सत्यम् आपाततः वाक्य अवलोकनेन तु तदेव ज्ञायते। किञ्च चन्द्रमसादिलोकमपि प्राप्य एषः तत्र कर्मफलभोगं प्राप्नोति इति कथनवेलायामपि श्रद्धारूपो भवति। श्रद्धायाः सोमो राजा समभवत्। सोमराजभावं सोमशरीरं चन्द्रमसशरीरं नाम तल्लोके विद्यमान भोगानुभव योग्यत्वेन रूपेण तच्छरीरं प्राप्नोति। तदानीमेव कर्म फलस्य तस्य भुक्तस्य भोगस्य संभवः। अन्यथा तु चन्द्रमसलोके भोगमेव इन्द्रादिलोके भोगमेव न प्राप्नोति। न प्राप्नोति चेत् पुण्यं क्षीणमेव न भवति। क्षीणं न भवति चेत् सः प्रत्यवरोहत्येव न। अतः सोमराजा भवति सोमो राजा भवति। भोगार्हशरीरम् अधिगच्छति इत्यर्थः। अतः तत्तल्लोके तत्तच्छरीरत्वमेव प्राप्नोति इति वक्तुं स्पष्टरूपेण वाक्यादीनां च विद्यमानत्वात् अत्रापि अवरोहणसन्दर्भे वायुर्भूत्वा आकाशं प्राप्य अभ्रो भूत्वा मेघो भूत्वा प्रवर्षति इति स्पष्टरूपेण विद्यमानत्वात् तत्तद्भावमेव प्राप्नोति। नाम तत्तच्छरीरकः एव भवति। वायुशरीरकः आकाशशरीरकः अभ्रशरीरकः इत्येव भवति खलु इति प्रबलरूपेण तद्भावः एव तच्छरीरः एव इत्याकारकस्य पूर्वपक्षस्य प्राप्तौ उच्यते तत्स्वाभाव्यापत्तिः। कुतः? उपपत्तेः। तस्य स्वभावः स्वभावस्यापि भावः स्वाभाव्यः। तत्स्वभावस्य सदृशता इत्यर्थः। वायु सदृशता आकाश सादृश्यं मेघ सादृश्यं जल सादृश्यं तदेव प्राप्नोति। तत्तच्छरीरः भवति इति वक्तुं कापि उपपत्तिः नास्ति। अत्र मनुष्यलोके देवतिर्यक् जङ्गमस्थावररूपेण तत्तच्छरीरो भवति। यतोहि अत्र कर्मफलभोगः कार्यः। अत्र कर्मादिकमनुष्ठाय तदनुगुणत्वेन रूपेण स्वर्गादिफलं प्राप्नोति। अतः स्वर्गलोकं गच्छति प्रविशति। तत्र सोमो राजा भवति। सोमराड्रूपत्वं समवाप्नोति। यतोहि तत्र कृतस्य पुण्यस्य फलस्य भोगः कार्यः। भोगस्तु विना शरीरं न भवति। अतः सोमशरीरो भूत्वा अमृतशरीरः इत्यर्थः। सोमशरीरः इत्यस्य मृतिरहित क्षीणतारहित शरीरं। भोगार्थं तादृशमेव खलु शरीरमपेक्षितं। शरीरे वीर्यं सामर्थ्यं क्षीणं भवति चेत् भोगो भवितुं नार्हति। वीर्यवत्तरेणैव शरीरेण भोगादिकं सम्भवति। अतः
अमृतमयं शरीरं भोगार्हत्वेन रूपेण विद्यमानं तत्तादृशं शरीरम् अवाप्य तत्र सोमो राजा भवति, तत्र भोगं प्राप्नोति। अतः भोगसमनन्तरम् अन्ते क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति तु प्रत्यवरोहणसन्दर्भे तत्तल्लोके आकाशलोके वा भवेत्, वायुलोके वा भवेत्, मेघलोके वा भवेत्, एतस्य कृते कोऽपि कर्मफलभोगः नास्ति। सति च कर्मफलभोगे तत्र शरीरादिकम् अवाप्तव्यं। भोगस्यैव अभावात् केवलं प्रत्यवरोहणमेव, अवरोहणार्थम् अपेक्षितत्वेन रूपेण तत्सादृश्यमेव अवाप्य समायाति इत्यर्थः। आगमनमेव खलु अपेक्षितं, तत्सदृशः भवेत्। तदर्थं यादृशं लघुशरीरम् अपेक्षितं तत्तादृशं सादृश्यं तद्लाघवम् अवाप्य समायाति इत्यर्थः। अहं कदाचित् वदामि अपि पैराचूट्वत् इति। आकाशात् पतति इति चेत् तदानीम् आघातो भवति। तद् आकाशलोके आगन्तुं योग्यत्वेन रूपेण अपेक्षितं साधनमेव उपयुज्य पैराचूट् रूपेण विद्यमानं किमपि उपयुज्य मन्दं शरीरस्य कृते कुत्रापि घातः एव यथा न भवेत् तथा अवरोहणं करोति। तत्र पैराचूट् इत्याकारकं तु विमानं नास्ति, अन्यत् किमपि तत् हेलिकाप्टर् अपि नास्ति, परन्तु तत्सदृशं किमपि तत् नाम अवरोहणयोग्यत्वेन रूपेण अपेक्षितत्वेन रूपेण विद्यमानं किमपि लघु साधनमेकमुपादाय समागच्छति खलु, तद्वत् तत्सदृशो भूत्वा एव तस्मात् अग्रे अग्रे आगन्तुं शक्नोति। अतः तच्छरीरभावस्य तत्र अपेक्षायाः अभावात् तच्छरीरो न भवति। मेघशरीरो वा वायुशरीरो वा अभ्रशरीरो वा जलशरीरो वा भूत्वा आयाति इति न। जलसादृश्यं, मेघसादृश्यं, वायुसादृश्यम् एवम् आकाशसादृश्यं च अवाप्य स्वाभाव्यमेव अवाप्य समायाति। तदानीमेव कर्मफलभोगार्थम् इदं शरीरं, तदानीमेव शरीरावाप्तिः, तदर्थमेव शरीरम् इन्द्रियादिकम् इत्यादिकम् इत्याकारकं यत् श्रुतिवचनादिकं शास्त्रवचनादिकं वर्तते तत् उपपद्यते, अन्यथा नोपपद्यते। अतः स्पष्टयति राद्धान्तस्तु आकाशादिप्राप्तौ सुखदुःख अनुभव अभावात्। आकाशादिप्राप्तौ तत्र किमपि सुखं वा दुःखं वा अनुभवति इति तु नास्ति। अतः तत् सादृश्यापत्तिरेव। परन्तु देवलोके, इन्द्रादिलोके, सोमलोके, चन्द्रमसलोके सोमादिशरीरमस्ति खलु चेत् तत् सुखदुःख अनुभवाय, सोमशरीरत्वं सुखानुभवाय। भूलोके देव तिर्यङ् मनुष्य इत्यादि कीटादि शरीरत्वं दुःखादि अनुभवाय। कर्मफलरूपेण प्राप्त सुखदुःखादीनाम् अनुभवाय। आकाशादिलोके वायुलोके अभ्रलोके वा किमपि सुखदुःखादिकं न अनुभवति। तत्किमपि तत्कृते कर्मानुगुणमपि नास्ति। कर्मानुगुणं भोक्तुमत्र आयाति। अतः आगमनवेलायां तत्सादृश्यापत्तिरेव। अतः प्रत्यवरोहप्रकारे तत्स्वाभाव्यापत्तिरेव। सुखदुःखानुभवाय हि सोमादिशरीरत्वं। तत्स्वाभाव्यापत्तिः आकाशादिसादृश्यापत्तिः। कुतः उपपत्तेः सुखदुःख अनुभवाभावोपपत्तेः। तदानीमेव आकाशलोके वायुलोके अभ्रलोके
सुखदुःख अनुभवाभावः इति तु सम्पद्यते। अन्यथा तत्रापि सुखदुःखादिकम् अनुभवति इत्यर्थः। तत्रापि सुखदुःखादिकम् अनुभवति इति चेत् तत्कृतेपि कर्मानुगुणत्वेन रूपेण तत्रापि सुखदुःखादिकम् अनुभवन्नेव समायाति इति वक्तव्यं। तर्हि तत्रापि कियत् पर्यन्तम् इति चेत् तत्तल्लोके विद्यमान पुनः सुखदुःखादीनां क्षयपर्यन्तम् इति वक्तव्यं। तर्हि तत्र क्षीणं नाभूत् मध्ये मध्येपि अवशिष्टं क्षीयते इत्यादिरूपेणापि पुनः कल्पनीयमापतति श्रुतिविरुद्धम्। अतः सुखदुःख अनुभव अभावोपपत्तेः आकाशादि सादृश्यापत्तिरेव तत्स्वाभाव्यापत्तिरुपपत्तेः इति एकसूत्रात्मकमिदमधिकरणं सम्पूर्णम्। श्रीमते रामानुजाय नमः। अग्रे पुनः अवरोहणम्। आरोहणे तु तत्तल्लोके आदित्यादिलोके चन्द्रमसलोके सर्वत्रापि स्वागतादिकं ते आगतस्य स्वागतं कुर्वन्ति। पुनः अग्रे तम् अग्रिमलोकार्थम् अनुमतिं यच्छन्ति इत्यादिरूपेण विद्यमानत्वात् तत्र विलम्बो भवति। अवरोहणसन्दर्भे तत्र विलम्बः अस्ति वा नास्ति, कुतः तत्र कुत्रापि लोकेषु अनुभवः नास्ति। आकाशादिसादृश्यमेव प्राप्नोति, वायुसादृश्यमेव प्राप्नोति, अभ्रसादृश्यमेव प्राप्नोति। तत्र कुत्रापि अनुभवस्य अभावात् शीघ्रमेव अवरोहणं, शीघ्रगतिः अवरोहणवेलायां। सत्यमेव खलु। परमपुरुषः परमात्मा अहं बहुस्यां प्रजायेया इति सङ्कल्पं करोति चेत् झटिति सङ्कल्पोत्तरकाले एव सर्वस्यापि समस्तस्य सृष्टिः भवेत्। तत् सा सृष्टिस्तु वेगेनैव भवति। सङ्कल्पसृष्टिः खलु, भगवत्सङ्कल्पायत्ता सृष्टिः सा। अतः तदानीं सर्जनम् इत्येवं रूपेण विद्यमानत्वात् तदानीं वेगेनैव भवति। यस्य यदा कर्मभोगः कार्यः तस्य तत्कृते तदानीं वेगेनैव अवरोहणम् आगत्य वर्षाद्वारा सस्येषु बीजरूपेण धान्यादिरूपेण स्वरूपमवाप्य पुरुषशरीरं गत्वा वीर्यरूपेण भूत्वा पञ्चमाहुतौ योषित्प्रवेशं करोति। अतः अत्र सर्वत्रापि वेगेनैव गतिः, शीघ्रगतिः तन्निर्धार्य उपपादयति। अवरोहतां जीवात्मनाम् आकाशादिषु स्थानेषु आकाशवायु अभ्र वर्षादिस्थानेषु शीघ्रगतिः नातिचिरेण विशेषात् अतिचिरेण न। चिरं नाम बहुकालम्, अतिचिरं नाम अतिबहुकालम्। अतिबहुकालमिति न, अत्यधिकबहुकालं तु न भवति। आकाशसादृश्यं प्राप्तव्यं, वायुसादृश्यं प्राप्तव्यम्, अभ्रसादृश्यं प्राप्तव्यं, जलसादृश्यं प्राप्तव्यं, तावदेव। अभ्रो भवेत्, जलं भवेत्, वायुर्भवेत् इति चेत् तदानीं विलम्बो भवति। जीवः वायुर्भवति, आकाशो भवति, एवञ्च अभ्रो भवति इति चेत् तत्कृते समयः अधिकादधिकः अपेक्षितः। यथा इदानीं लोकेपि पश्यामः, एकस्य पाषाणस्य कृते मृद्रूपेण भावः महतात् महत्काल अवधि अनन्तरमेव, अधिकादधिककाल अनन्तरमेव स्वरूपपरावृत्तिः भवति। जलं घनीभूतं भवेत् चेत् कियत्कालं प्राप्नोति,
अधिकादधिककालः अपेक्षितः। यद्यपि तत्र शीतकाले घनीभावं प्राप्नोति, शीतकाले प्राप्तघनीभावस्य अतिशायितरूपेण अत्यधिकादधिकसमयावधिस्थितिः भवति चेत् तदानीं तत् घनीभावेनैव अवतिष्ठते इत्यपि वक्तुं शक्यते। यत्र हिमालयादिस्थानेषु पाषाणसादृश्यं प्राप्तव्यं चेत् कियत्कालपर्यन्तं तत् जलं घनस्वरूपेण अवतिष्ठेत तदानीमेव तद्भवति। अतः तत्र तु तद्भावप्राप्तौ तच्छरीरप्राप्तौ तु समयावकाशः अधिकः अपेक्षितो भवति। भौतिकरूपेणापि वयं तत् आलोकयितुं शक्नुमः, परन्तु तत् सादृश्यावाप्तिः इति चेत् वेगेन भवति। अतः शीघ्रमेव गतिः तस्य जीवस्य इति विद्यमानत्वात् अवरोहणसन्दर्भे एतत् शरीरावाप्तिः न भवति, सादृश्यावाप्तिरेव इति यत् पूर्वं साधितं तदपि योग्यमेव इत्यर्थः। आकाशवायुधूम अभ्रमेघवर्षप्राप्तौ किं तत्र तत्र नातिचिरं तिष्ठति उत अनियमः इति संशयः। तत्र न अतिचिरं तिष्ठति, अनियमः इति पूर्वः पक्षः। नातिचिरेण इति विशेषवचनाभावात् राद्धान्तस्तु उत्तरत्र व्रीह्यादिभावे अतो वै खलु दुर्निष्प्रपततरम् इति विशिष्य चिरेण गमनवचनं ततः प्राचीनेषु अचिरगमनं द्योतयति इति आकाशादि यावद्व्रीह्यादिभावप्राप्ति नातिचिरं तिष्ठति इति। अतिचिरं नातिचिरं न अतिचिरं न नाम वेगेन इति सिद्धान्तः। तत्र तु नियमो नास्ति इति पूर्वः पक्षः। सत्यमपि एकरीत्या तु आकाशभावे विलम्बो न भवति, वायुभावे किञ्चित् विलम्बः, जलभावे अभ्रभावे ततोपि विलम्बः, अभ्रात् जलभावे ततोपि विलम्बः, जलेन पुनः सस्यादिकं बीजादिकं चेत् तत्र पुनः महान् विलम्बः, धान्यरूपेण अवस्थानं तद्धान्यं स्वीकृत्य भुक्तं भवेत्, तत् तत्रत्य सारतमभागः एव वीर्यरूपेण भवति। यतोहि तदेव खलु सामर्थ्यं। तत् योषिति प्रविशति चेत् पुरुषो भवति। धान्यादिकमपि सर्वं वीर्यस्वरूपेण प्राप्नोति इत्यपि न, तत्रापि कश्चन भागः एव तत्तादृशरूपेण भवति। वीर्यस्वरूपं प्राप्तमपि सर्वं पुरुषरूपेण भवति योषिति प्रविश्य इत्यपि न। तत्रापि यत् समर्थं योग्यम् अपेक्षितं कर्मानुगुणं च वर्तते तदेव तत्र पुरुषस्वरूपं प्राप्नोति, अन्यत् सर्वं पुनः नष्टं भवति। नाशं प्राप्य तु पुनः तत् उत्तरोत्तरगत्यर्थं निरीक्षणं कुर्वदेव भवति। पुनः अपि अत्रैव अन्यान्यरूपादिकं प्राप्य बहुकालानन्तरमेव तत् पुनः बीजादिरूपादिकं प्राप्तुं शक्नोति, धान्यादिरूपं प्राप्तुं शक्नोति। अतः स्पष्टयति अतिचिरेण न, महान् विलम्बो न भवति। कस्मात् कियत्पर्यन्तं
लोकात् लोकान्तरं प्राप्य धूम्रादिमार्गेण सोमलोकं प्राप्नोति। तत्र सोमो राजा भवति। तत्र तु कर्मानुगुणत्वेन रूपेण पुण्यानुगुणत्वेन रूपेण सुखादिकम् अनुभवति। अनन्तरमेव प्रत्यवरोहति। प्रत्यवरोहणवेलायां तु सादृश्यभावः एव तत्तत् सादृश्यभावेन प्रवर्षति धान्यो भवति। धान्यस्वरूप अनन्तरं वीर्यरूपेण भूत्वा पुनः पुरुषरूपेण भावः अस्ति खलु, तत्र विलम्बो भवति। परन्तु स्वर्गात् अवरोहणसन्दर्भे आकाशादिभावादारभ्य प्रवर्षपर्यन्तेषु भागेषु वेगेनैव भवति। तत्र वेगेन भवति इति वक्तुं किमपि प्रमाणं नास्ति खलु वाक्यं इति चेत्। धान्यादिभावे पुनः विलम्बो भवति इत्याकारकः अंशः निगदितः, तेन अत्र विलम्बो नास्ति इति निश्चेतुं शक्यते। स्पष्टयति व्रीह्यादिभावे अतो वै दुर्निष्प्रपततरम्। व्रीहिभावं प्राप्नोति चेत् सः वीर्यभावमेव प्राप्नोति इति नार्थः। व्रीहयः अपि सर्वे पुरुषेण भुक्ताः एव न भवन्ति। भोगेऽपि आगताः केचन एव जीर्णतामपि प्राप्नुवन्ति। वैश्वानरग्नौ अग्नौ पाकं प्राप्नुवन्ति। प्राप्तपाकात् कश्चन अंशः एव सारतमभागः सः वेद्यरूपेण भवति। अन्यत् सर्वं तु पुरीषरूपेण बहिरायाति, व्यर्थमेव भवति। अत्यल्पभागः एव एवं रूपेण भवति। अतः वदति व्रीह्यादिभावेन पुरुष योषिद्योनि प्रवेशपर्यन्तः यः भागः वर्तते सः भागः अत्यधिक प्रयासेनैव उपादाय अग्रेसार्यः। तत्र महान् विलम्बो भवति। एतादृश अवस्थादिकम् अत्यन्तं दुर्निष्प्रपततरं दुःखेन तर्तुं योग्यत्वेन रूपेण विद्यमानं महद्भाग्यं किमपि विशेषादिकं वर्तते चेदेव तत् तादृशरूपेण भवितुमर्हति। अत एव वदन्ति खलु एकैकं धान्यकणमपि यस्य यस्य कृते यत्र यत्र यदा यदा भुक्तं भवेदिति तत्तद् धान्यस्य उपरि एव भगवता प्रजापतिना चतुर्मुखेण लिखितमेव भवेत्। वदन्ति हिंदी भाषायां धाने पे लिखा है खाने वालों का नाम। प्रत्येकस्मिन्नपि धान्ये तत्तादृशं वर्तते। कस्य मुखे गच्छति, कः स्वीकरोति, स्वीकृतं सः तस्य मुखे गच्छति वा अथवा अधस्तात् पतति वा, मुखे पतनात् प्राक् तदीय पात्रेऽपि आगच्छति वा न वा, भगवत्समीपं गच्छति वा न वा, गतमपि कियत् एतस्य कृते देवांशरूपेण आगच्छति, आगतमपि एतस्य उदरे कियत् गच्छति, अन्ये ये केचन स्वकीय कर्मानुगुणत्वेन रूपेण अन्यदन्यत् स्वीकृत्य गच्छन्ति। अन्ततो गत्वा एतस्य कृते तत्तादृशं धान्यम् उपलब्धं भवति। तेन तत्तादृश सामर्थ्यविशेषरूपं सृष्टं भवति। तत् प्रविश्य पुरुषरूपताम् अधिगच्छति। अतः पुनः धान्यादारभ्य महान् विलम्बः एव। अतः तत्पूर्वम् उपरिष्टात् अधः प्राप्तिपर्यन्त अवसरः यो वर्तते,
वायुर्भूत्वा आकाशो भूत्वा वायुर्भूत्वा अभ्रो भूत्वा प्रवर्षति तत्रैव वेगेन भवति अन्यत्र तु न वेगेन पुनः। अतः स्पष्टयति धान्यादिभावे दुर्निष्प्रपततरम् इति उक्तत्वादेव हेतोः तत्पूर्वतनभागेषु एतेषु सादृश्यापत्तिः इत्येव उक्तत्वात् अत्र अतिचिरेण भवति नातिचिरेण भवति। नाम कथनवेलायामपि अतिवेगेन इति नोक्तम्, अतिशीघ्रं न भवति। अतिशीघ्रं न भवति इति नाम वेगेन भवति इत्यर्थः। अतः नातिचिरेण इत्येवं रूपेण चिरं बहुकालम्, अतिचिरम् अतिबहुकालं, न अतिचिरम् अतिबहुकालं न भवति। कालो भवति, अत्यधिकबहुकालः न भवति। हम भी बोलते हैं ना, समय तो होगा परंतु बहुत समय नहीं होगा, नरिया टाइम वांक्योर्ले एवं रूपेण नातिचिरम् इत्येवं रूपेण उपपादयति। अतः उत्तरत्र व्रीह्यादिभावे अतो वै खलु दुर्निष्प्रपतरम् इति विशिष्य चिरेण गमनवचनं। चिरेण इति चेत् बहुकालमेव तत्र गमनं भवति। ततः प्राचीनेषु अचिरगमनं द्योतयति। अत्र चिरगमनं प्रोक्तं चेत् तत्प्राक्तनेषु अचिरगमनं द्योतितमेव भवति, प्रकाशितमेव भवति, ज्ञातमेव भवति। अतः आकाशादि यावद्व्रीह्यादिभावप्राप्ति, आकाशादारभ्य व्रीह्यादिधान्यप्राप्तिपर्यन्तेषु भागेषु वेगेन इत्यर्थः नातिचिरं तिष्ठति, शीघ्रं गच्छति इत्यर्थः, अति अल्पकालं तिष्ठति इति। नातिचिरेण कुतः? विशेषात् तत्र धान्यादिभावे भावे विशेषविधानात् तत्पूर्वतनभागे सः अतिशीघ्ररूपेण गमनविशेषः इत्याकारकः ज्ञातो भवति इत्यर्थः इति। नातिचिरेण विशेषात् इति एकसूत्रात्मकमिदं नातिचिराधिकरणं सम्पूर्णम्। तदग्रे अन्याधिष्ठिताधिकरणं तदग्रिमे वर्गे आरोपयामः। जय श्रीमन्नारायण।